भगवते वासुदेवाय। अथ त्रयोदशोऽध्यायः। सूत उवाच। विदुरस्तीर्थयात्रायां मैत्रेयादात्मनो गतिं ज्ञात्वा गाद्धास्तिनपुरं तया वाप्तो विवित्सितः। यावतः कृतवान् प्रश्नान् शक्ता कौसारवाग्रतः। जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः। तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः। धृतराष्ट्रो युयुत्सुश्च सूतः शारद्वतः पृथा। गान्धारी द्रौपदी बृहन्मन् सुभद्रा चोत्तरा कृपी। अन्याश्च जामयः पाण्डोर्ज्ञातयः ससुताः स्त्रियः। प्रत्युज्जग्मुः प्रहर्षेण प्राणं तन्व इवागतम्। अभिसङ्गम्य विधिवत् परिस्वङ्गाभिवादिनैः मुमुचुः प्रेम बाष्पौघं। विरहौत्कण्ठ्य कातिराः राजा तमर्हयाञ्चक्रे कृतासन परिग्रहम्। तं भुक्तवन्तं विश्रान्तमासीनं सुखमासने। प्रश्रयाविनतो राजा प्राहतेषां च शृण्वताम्। युधिष्ठिरुवाच। अपि स्मरथ नो युष्मत् पक्षच्छाया समेधितान्। विपद्गणाद्विषाज्ञादि मोचिता यत्समात्रिकाः। कया वृत्त्या वर्तितं वश्चरद्भिः चितिमण्डिलम्। तीर्थानि क्षेत्रमुख्यानि सेवितानि ह भूतले। भवद्विधा भागवतास्तीर्थभूताः स्वयं विभो। तीर्थि कुर्वन्ति तीर्थानि स्वान्तस्थेन गदाभ्रता। अपि नः सुहृदस्तात् बान्धवाः कृष्णदेविताः। द्रष्टाः श्रुता वा यदवः स्वपुर्यां सुखमासते। इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत्। यथानुभूतं क्रमशो विना यदुकुलक्षयं। नन्वप्रियं दुर्विसहं नृणां स्वयमुपस्थितं। नावेदयत् सकरुणो दुःखितान् द्रष्टुमक्षिमः। कञ्चित् कालमथावात्सीत् सत्क्रतो देववत्सुखम्। भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन्। अबिभ्रदर्यमादण्डं यथावदघकारिषो। यावद्दधार शूद्रत्वं शापाद्वर्षशतं यमः। युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रं कुलन्धरम्। भ्रातृभिर्लोकपालाभैः मुमुदे परया श्रिया। एवं ग्रहेषु सक्तानां प्रमत्तानां तदीहया। अत्यक्रामदविज्ञातः कालः परमदुस्तरः। विदुरस्तदभिप्रीत्य धृतराष्ट्रमभाषत। राजन्निर्गम्यतां शीघ्रं पश्येदं भयमागतम्। प्रतिक्रिया नायस्येह कुतश्चित् कर्हिचित् प्रभो। स एव भगवान् कालः सर्वेषां नः समागतः। येन चैवाभिपन्नोऽयं प्राणैः प्रियतमैरपि। जनः सद्यो वियुज्येत किमुतान्यै धनादिभिः। पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतं वयः। आत्मा च जरया ग्रस्तः परिगेहमुपाससे। अहो महीयसी जन्तुर्जीविता सायया भवान्। भीमापवर्जितं पिण्ड मा दत्ते गृहपालिवत्। अग्निर्निसृष्टो दत्तश्च गरोदाराश्च दोषिताः। यतं क्षेत्रं धनं येषां तद्दत्तैरसुभिः कियत्। तस्यापि तव देहोऽयं प्रपणस्य जिजीविषोः। परैत्यनिच्छितो जीर्णो जरया वाससि इव। गतस्वार्थमिमं देहं विरक्तो मुक्तिबन्धनः। अविज्ञातगतिर्जह्यात् स वै धीर उदाह्यतः। यः स्वकात् परतो देह जातनिर्वेदयात्मवान्। हृदि कृत्वा हरिं गेहात्
प्रव्रजेत् स नरोत्तमः। अथोदीचीं दिशं यातु स्वैरज्ञात् गतिर्भवान्। यतोर्वाक्प्रायसः कालः वंसां गुणविकर्षणः। एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधित आजमीढः। चित्वा शेषो स्नेहपाशान्द्रणिम्नो निश्चक्रां भ्रातृसन्दर्शिताध्वा। पतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी। हिमालयं न्यस्तदण्डप्रहर्षं मनस्विनामिव सत्सम्प्रहारः। अजातशत्रुः कृतमैत्रो हुताग्निर्विप्रान् नत्वा तिलवो भूमिरुक्मैः। गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत् पितरौ सौबलीं च। तत्र सञ्जयमासीनं पप्रच्छोद्विग्नमानसः। गावल्गडे पुनस्तातो वृद्धो हीनश्च नेत्रयोः। अम्बा चाहत पुत्रार्ता पितृव्यः क्व गतः सुहृत्। अपि मय्य कृतप्रज्ञे हतबन्धो स भार्यया। आसंस्मानः समिलं गङ्गायां दुःखितोपतत्। पितर्युपरते पाण्डवो सर्वान्नः सुहृदः शिशून्। आरक्षतां व्यसनतः पितृव्यौ क्व गतावितः। सूत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरह कर्षितः। आत्मेश्वरमचक्षाणो न प्रत्याहाति पीडितः। विमृज्याश्रोणिपाणिभ्यां दिष्टभ्यात्मानमात्मना। अजातशत्रुं प्रत्यूचे प्रभो पादावनुस्मरन्। सञ्जय उवाच नाहं वेदव्यवसितं पित्रोर्वः कुलनन्दन। गान्धार्या वा महाबाहो मुसतोऽस्मि महात्मभिः। अथा जगाम भगवान् नारदः सहितुम्बुरुः। प्रत्युत्थायाविवाद्याः सानुजोऽभ्यर्चयन्निव। युधिष्ठिरुवाच नाहं वेद गतिं पित्रोर्भगवन् क्व गतावितः। अम्बा वाहत पुत्रार्ता क्व गता च तपस्विनी। कर्णधार इवापारे भगवान् पारदर्शिकः। अथा बभासे भगवान् नारदो मुनिसत्तमः। मा कञ्चन शुचो राजन् यदीश्वर वसं जगत्। लोकाः सपाला यस्येमे वहन्ति बलिमीसितुः। स संयुनक्ति भूतानि स एव वियुनक्ति च। यथा गावो नसि प्रोतास्तन्त्यां बद्धा स्वदामभिः। वाक्तन्त्यां नामभिर्बद्धा वहन्ति बलिमीसितुः। यथा क्रीडोपस्कराणां संयोगविगमाविह। इच्छया क्रीडितुः स्यातां तथैवेसेच्छया नृणाम्। यन्मन्यसे ध्रुवं लोकम् अध्रुवं वा नाचोभयम्। सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात्। तस्माञ्जह्यङ्ग वैक्लव्यमज्ञानकृतमात्मनः। कथं त्वनाथाः कृपणा वर्तेरस्ते च मां विना। कालकर्म गुणाधीनो देहोऽयं पाञ्चभौतिकः। कथमन्यास्तो गोपायेत् सर्पग्रस्तो यथा परम्। अहस्तानि सहस्तानामपदानि चतुष्पदां। फल्गूनि तत्र महतां जीवो जीवस्य जीवनं। तदिदं भगवान् राजन् नेक आत्मात्मनां स्वदृक्। अन्तरोऽनन्तरो भाति पश्यतं माययोरुधा। सोऽयमद्य महाराज भगवान् भूतभावनः। कालीरूपोऽवतीर्णो स्यामभावाय सुरद्विषां। निष्पादितं देवकृत्यमवशेषं प्रतीक्षते। तावद्योऽयमवेक्षध्वं भवेद्यावदेहेश्वरः। धृतराष्ट्रः सह भ्रात्रा गान्धार्या च स्वभार्यया। दक्षिणेन हिमवत् ऋषीणामाश्रमं गतः। श्रोतोभिसप्तोभिर्या वै स्वर्धुनी सप्तधा व्यधात्। सप्तानां प्रीतये नाना सप्तस्त्रोतः प्रचक्षते। स्नात्वानु सवनं तस्मिन् हुत्वा चाग्निं यथाविधि।
अवभक्ष उपशान्तात्मा स आस्ते विगतैषडः जितासनो जितश्वासः प्रत्याहत षडिन्द्रियः हरिभावनयाध्वस्त रजः सत्त्वतमोमलः विज्ञानात्मनि संयोज्य चित्रज्ञे प्रविलाप्यतम् ब्रह्मण्यात्मानमाधारे घटाम्बरमिवाम्बरे वस्तुमाया गुणोदर्को निरुद्ध कर्णाशयः निवर्तिताखिलाहार आस्ते स्थाणु रिवाचलः तस्यान्तरायुमैवा भोः सन्न्यस्ताखिलकर्मिणः स वा अद्यतनाद्राजन् परतः पञ्चमेहने कलेवरं हास्यति स्वं तच्च भस्मी भविष्यति दह्यमाने निभिर्देहे पत्युः पत्नी सहोटजे बहिः स्थिता पतिं साध्वी तमग्निमनुवीक्षति विदुरस्तु तदाश्चर्यं निशाम्य कुरुनन्दन हर्षशोकयुतस्तस्मात् गन्तातीर्थनिसेवकः इत्युक्त्वाथारोहत् स्वर्गं नारदः सहतुम्बुरुः युधिष्ठिरो वचस्तस्य इति कृत्वा जहाच्छुचः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषेयोपाख्याने त्रयोदशोऽध्यायः। श्रीकृष्णार्पणमस्तु।